य नमः ॐ विघ्नेश्वराय नमः ॐ गजाननाय नमः ॐ एकदन्ताय नमः ॐ वक्रतुण्डाय नमः ॐ नम्बोदराय नमः ॐ धूम्रवर्णाय विकटाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ बालचन्द्राय नमः ॐ सिद्धिविनायकाय नमः ॐ हीरम्भाय नमः ॐ पूर्वजाय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ गणाध्यक्षाय नमः ॐ विघ्नहर्ते नमः ॐ देवदेवाय नमः नमः ॐ शिवपुत्राय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वकारेश्वराय नमः ॐ सुमुखाय नमः ॐ दुर्मुखाय हरा बुद्धिप्रियाय नमः ॐ बुद्धिदाय नमः ॐ शान्ताय नमः ॐ ब्रह्मचारिणे नमः ॐ सर्वप्रियाय नमः ॐ सर्वसिद्धाय नमः ॐ भक्तवत्सलाय नमः ॐ आनन्दाय नमः ॐ शक्तिसंयुक्ताय नमः ॐ भक्तरक्षकाय नमः ॐ देवाय नमः ॐ महागणपतये नमः शिवात्मजाय नमः ॐ अव्ययाय नमः ॐ अविनाशिने नमः ॐ गौरीसुताय नमः ॐ गणनायकाय नमः ॐ भक्तसुरक्षाय नमः ॐ करुणाकराय नमः ॐ करुणासागराय नमः ॐ कृपानिधये नमः ॐ कृपाशिलाय नमः ॐ मङ्गलप्रदाय नमः ॐ सौम्याय नमः ॐ सुलभाय नमः ॐ सुबुद्धाय नमः ॐ सर्वदाय नमः ॐ सर्वज्ञाय नमः ॐ सर्वदर्शिने नमः ॐ सिद्धाय नमः ॐ सिद्धिसाधकाय नमः ॐ सुराध्यक्षाय नमः ॐ योगिने नमः ॐ योगेश्वराय नमः ॐ योगात्मने नमः ॐ योगसाधनाय नमः ॐ भक्तप्रियाय नमः ॐ भक्तपालकाय नमः ॐ भ तर्तिहत्रे नमः ॐ सर्वमङ्गलमङ्गलाय नमः ॐ मङ्गलकराय नमः ॐ कल्याणप्रदाय नमः ॐ विश्वकर्ते नमः ॐ विश्वधारिणे नमः विश्वसाक्षिण नमः ॐ विश्वनाथाय नमः ॐ विश्ववन्दिताय नमः ॐ विश्वेश्वराय नमः ॐ विश्वात्मने नमः ॐ परमात्मने नमः ॐ परब्रह्मणे नमः ॐ परमेश्वराय नमः ॐ अनन्ताय नमः ॐ सत्याय नमः ॐ सनातनाय नमः ॐ अद्वितीयाय नमः ॐ अव्यक्ताय नमः ॐ अच्युताय नमः ॐ अक्षराय नमः ॐ अमेयाय नमः ॐ अप्रमेयाय नमः ॐ निराकराय नमः ॐ निराञ्जनाय नमः ॐ निराधाराय नमः ॐ निरुपमाय नमः ॐ निर्गुणाय नमः ॐ निर्विकाराय नमः ॐ ॐ निष्कलङ्काय नमः ॐ निष्पापाय नमः ॐ निर्भयाय नमः ॐ भक्तनिधये नमः ॐ भक्तसारथये नमः ॐ भक्तसखाय नमः ॐ भक्तबन्धवे नमः ॐ भक्तदेवताय नमः ॐ भक्तवरदाय नमः ॐ भक्तपूजाय नमः ॐ भक्तनमस्तुताय नमः ॐ भक्तरक्षिताय नमः ॐ भक्तविघ्नविनाशयाय नमः ॐ भक्तकामफलप्रदाय नमः ॐ श्रीगणपतये नमः ॐ श्र श्रीविघ्नेश्वराय नमः